Kanyadana. Please, all the sponsors, please come here. Upata, Samasta, Ulitakshaya, Dara, Sri Parameshwara, Pretyartham, Akhilanda Koti, Brahmanda, Mayakasya, Srishti, Sthiti, Samhara, Tirobhava, Anugraha, Praya, Avirbhuta, चतुष्षष्ठी कलामया विजृंभिता श्री मीनांबिका समेता सोमसुंदरेश्वर स्वामी देवता प्रीत्यर्थं दशपूर्वेशा दशापरेशा मध्वंशाना मातृवंशाना नरकात उत्तीर्य शाश्वत ब्रह्मलोक सुखनिवास सिद्ध्यर्थं श्री मीनांबिका सोमसुंदरेश्वर स्वामी तिरुकल्याण महोत्सवांग कन्यादानम् अहं करिष्ये ओम वराहत परभ्रंजोरे परमहात पर त्रयार्षे प्रवरान्विता कन्यां कनकसम्पन्नां कनकाभरणैर्यदा दास्या विष्णवे तुभ्यं ब्रह्मलोके जिगीषया कन्यां कनकसम्पन्नां कनकाभरणैर्यदा दास्या विष्णवे तुभ्यं ब्रह्मलोके जिगीषया सहमानाय निव्याधिन आप्याधिने नाम पतये नमः तपभाय निषङ्गिणे स्तेनानां पतये निषङ्गिण इषुतिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः सुखाविभ्याजिहागं सद्धामश्वरां परये नमो नमोऽसिमध्यो नक्तञ्चरद्भ्यः प्रभृन्तानः गिरिधराय कुलञ्चानां पतये नमो नमः इषमत्यो धन्वाविभ्यश्च भो नमो नमः आदन्वानेभ्यः प्रतिदधाने भो नमो नमः आयच्छद्भ्यो सुदद्भ्यश्च भो नमो नमस्यद्भ्यो विद्यद्भ्यश्च भो नमः आशीनेभ्यश्च भो नमो नमः जाग्रद्भ्यश्च भो नमस्तिष्ठद्भ्यो नावद्भ्यश्च भो नमः सभाभ्यश्च सभावलिभ्यश्च भो अश्वेभ्यश्ववलिभ्यश्च भो नमः व्याधिनेभ्यो विविध्यन्तेभ्यश्च भो नमवगणाभ्यस्त्रिगंहतेभ्यश्च भो नमः वृक्षवलिभ्यश्च भो नमः व्रातेभ्यो व्रातपलिभ्यश्च भो नमः गणेभ्यो गणपतिभ्यश्च विरोपेभ्यो विश्वरूपेभ्यश्च भो नमः महद्भ्यः क्षल्लकेभ्यश्च भो नमः रथेभ्यो रथेभ्यश्च भो रथेभ्यो रथपतिभ्यश्च भो नमः सेनाभ्यश्च सेनानिभ्यश्च भो नमः सङ्ग्रहेद्रभ्यश्च भो नमः सक्षभ्यो रथकारेभ्यश्च भो नमः कुलालेभ्यः कर्मारेभ्यश्च भो नमः कुञ्जिष्टेभ्यो निधारेभ्यश्च भो नमः धन्वगणभ्यश्च भो नमः मृगयभ्यश्च वनभ्यश्च भो नमः स्वभ्यश्च वनभ्यश्च भो नमः रुद्राय नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शुचिकण्ठाय च नमः कवर्धिने च व्यक्तकेशाय च नमः सहस्राक्षाय च नमागदिशाय च विष्टाय च नमामेधिष्टमाय च शुमते च नमः
वाय वामनाय नमः भगदाय वर्षेयसाय नमः वर्धाय संवर्धनाय नमः अग्र्याय च प्रथमाय नमः जराय नमः शीघ्राय च शेभ्याय नमः ऊर्म्याय च वस्वन्याय नमः स्रोतस्याय च द्वीप्याय च नमः ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमः मध्यमाय च अपकल्पाय च नमः जगन्याय च नमः स्वाभ्याय च प्रतिसर्जाय च नमः जाम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः स्वाक्याय च न्याय च नमः वन्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः काशरधाय இங்கே எப்படி போங்க अनयोर्दर्पणयोः श्रद्धाभक्त्या समर्पिता इदं वस्त्रम् इदम् आराधनपात्रं श्री सोमसुन्दरेश्वर स्वामी प्रीतिकामयमानः श्री वीराम्बिकादेवी प्रीतिकामयमानः तुभ्यमहं सम्प्रदते नमः नमः श्री लक्ष्मी गजगम्बकुङ्कुमवंश निधिः पूर्वाचार्यकृपापयोनिधिकरैः विवेशनो जानुमान् श्रीवैरकैरालयः येनैवागमनोत्तमै प्रतिदिनं कुर्यात् सदा मङ्गलम् सुलग्ना सावधाना सुमुहूर्ता सावधाना श्रीलक्ष्मीनारायण ज्ञान सावधाना आशीर्वाद